संस्कृतं न केवलं भारतीया पुरातनी भाषा, इयन्तु वैश्विकी भाषास्ति इति सबलं सप्रमाणं च प्रतिपादयति संस्कृतव्रतः संस्कृतोपासकः आचार्यः डाक्टर चांद किरण सलूजा। संस्कृत संवर्धन प्रतिष्ठानाय एव समर्पित जीवनः बहुभाषाविद् अयं महाजनः मनोमोहक संवादक्रमे विशदीकरोति संस्कृत विषयकं स्वीयं उदात्त चिन्तनम्। वार्तावल्यां स्वागतं भवते डॉक्टर सलूजा महाभाग। भवान् तावत् शिक्षाशास्त्र प्रवीणः, ज्ञातुम् इच्छामि साम्प्रतिके काले संस्कृत शिक्षण प्रविधिः कीदृशो भवितव्यः। प्रथमं ममापि नमस्कारः। कस्यापि भाषायाः अथवा कस्यापि विषयस्य शिक्षणं सामान्यं नास्ति। सत्यं। प्रत्येकं शिक्षणस्य किमपि प्रयोजनं भवति, प्रयोजनम् अधिकृत्य एव शिक्षणस्य प्रक्रिया निर्धार्यते। केवलम् इदमेव न, यान् वयं पाठयामः तेषां प्रकृतिः कीदृशी अस्ति। अत एव शिक्षाशास्त्रे एकः शब्दः वर्तते, शिक्षणशास्त्रम् इति, आङ्ग्लभाषायां पेडागोजी इति, हिन्दीभाषायां पुनः शिक्षणशास्त्रं। तया दृष्ट्या यदि पश्यामः, संस्कृतस्य शिक्षणस्य प्रयोजनं यद्यपि एकं दृश्यते, परन्तु एकं प्रयोजनं न अस्ति। संस्कृतस्य अनेकानि प्रयोजनानि सन्ति। पुनः विषयस्य स्वरूपमपि कथम् अस्ति, संस्कृतं केवलं संस्कृतं न, संस्कृतस्य भिन्नभिन्नप्रयोगाः ये सन्ति तत्रापि भिन्नता दृश्यते। NCF इति कथ्यते, नेशनल् करिकुलं फ्रेम्वर्क् अथवा राष्ट्रियपाठ्यचर्या इति, तत्र बहु स्पष्टरूपेण उक्तमस्ति संस्कृतस्य शिक्षणं प्रथमभाषारूपेण भवेत्। अतः प्रथमभाषारूपेण अस्ति, द्वितीयभाषारूपेण अस्ति अथवा मातृभाषारूपेण अस्ति, तदापि शिक्षणस्य स्वरूपं। पुनः यदि अहं संविधानं पश्यामि, संविधाने विशेषरूपेण उक्तम् अस्ति यदा यदा आधुनिकशब्दावल्याः आवश्यकता भविष्यति तदा संस्कृतस्य साहाय्यं स्वीकरणीयं। संस्कृतस्य शिक्षणं संस्कृतमाध्यमेन भवेत् इदं कठिनं कार्यं न अस्ति, परन्तु परिवेशस्य निर्माणस्य आवश्यकता आसीत्। शोभनं, संस्कृतस्य परिवेशः निर्मातव्यः अस्माभिः। महोदय, संस्कृतं प्रति जनानां रुचेः अभावाय किं कारणम् अनुभवति भवान्, के च सन्ति तत्र उपायाः रुचिवर्धनाय? अहं तु कदापि न अनुभवामि यत् रुचिः तत्र न वर्तते। सर्वाधिका उत्साह येषां यस्य कृते अस्ति संस्कृतस्य कृते अस्ति। कथं जनाः आगच्छन्ति संस्कृतं पठितुम्? अहं कथं कथयामि तेषां रुचिः नास्ति, अध्यापकानां पाठनार्थं तथा कौशलं नास्ति। एवं यस्य कृते सामग्री निर्मिता अस्ति, यदा अहं कथयामि अध्यापकानां कृते, तत्र मम अभिप्रायः अस्ति ये अपि येन केन अपि प्रकारेण पाठयन्ति, अनेके अध्यापकाः सम्यक् रूपेण यदा पाठयन्ति, पाठनम् अर्थात् मूलतः विषये रुचिः यदि अस्ति तदा एव पाठनमपि आगच्छति। सम्यक् सम्यक्। अहं चिन्तयामि संस्कृतस्य रुचेः अभावः न अस्ति, संस्कृतं पठित्वा तेषां कौशलं तत्र भवेत्, तत्र काचित् समस्या अस्ति। अस्तु, तत्र अहम् उत्तरं पूर्वमपि दत्तवान्। पूर्वम् अस्माभिः चिन्तनीयं मम शिक्षणस्य प्रयोजनं किम्, अहं किं प्राप्तुम् इच्छामि। जनाः गीतां पठितुम् इच्छन्ति, जनाः वेदान्तं पठितुम् इच्छन्ति, जनाः औषधम् आयुर्वेदं पठितुम् इच्छन्ति, जनाः योगं पठितुम् इच्छन्ति, जनाः पुराणानि पठितुम् इच्छन्ति। किम् अस्माकम् अध्यापका अवगच्छन्ति एतेषां ग्रन्थानां भाषायाः स्वरूपं कथं भिन्नम् अस्ति? यदि अहम् औषधमेव न जानामि कथमहं दास्यामि? आवश्यकता कीदृशी तदा वर्तते? अत एव भवान् यत् पृच्छति तत्र प्रयोजनस्य स्पष्टतायाः आवश्यकता अस्ति। शिक्षणस्य विषयस्य स्वरूपस्य ज्ञानम् अपि अस्माकं कृते भवेत्, पुनः यः पठति तस्य अपि स्वरूपं मम पुरतः भवेत्। महोदय, शिक्षकवृत्तिषु संस्कृतज्ञः अन्यतमः, अद्यतनकाले प्रशासनेन शिक्षकनिर्माणे का प्रक्रिया अनुसर्तव्या? सम्यक् पृष्टवान्। अत्र पुनः अहं किञ्चित् योजयामि, किमर्थं जनाः चिन्तयन्ति कि संस्कृतं पठित्वा ते केवलं शिक्षकाः एव भविष्यन्ति? किम् अन्यानि
स्थलानि न सन्ति किम् सन्ति किम् कोपि संस्कृतं पठित्वा न्यायक्षेत्रं गन्तुं समर्थः नास्ति किम् सत्यं कोपि संस्कृतं पठित्वा संपादकः भवितुं समर्थः नास्ति किम् कोपि संस्कृतं पठित्वा चलचित्र दिशायां चलचित्र निर्माणे यत्र तु नाटकानि संस्कृते एव आसन् किमर्थं न तत्र न गच्छ तत्र गच्छन्ति कथनेन अभिप्रायः अस्ति अधुना तु प्रशासनिकसेवायामपि संस्कृतं तत्र वदति अनुवादकानां कृते अपि संस्कृतं तत्र अनिवार्यम् अस्ति लेखनसन्दर्भे तु अस्ति एव अहं चिन्तयामि विभिन्नानि स्थानानि सन्ति तत्र ते संस्कृतस्य जनः गन्तुं समर्थः परन्तु यदा भवान् संस्कृतशिक्षणसन्दर्भे चर्चां करोति तत्र पुनः सर्वकारः किं करिष्यति भिन्नवार्ता सर्वकारः तु केवलं प्रबन्धनं करोति मूलं कार्यं ये शिक्षाविद्जनः सन्ति तेषाम् अस्ति महोदय संस्कृतस्य राष्ट्रियम् अन्ताराष्ट्रियं भागधेयं कथं कारकं भवान् अवलोकयति संस्कृतं तु अन्ताराष्ट्रियभाषा एव अस्ति सत्यं कारणं स्पष्टम् अस्ति अधुना सर्वत्र प्रचार्यते प्रसार्यते च यत् ग्लोबल् विलेज् अधुना वदन्ति न वयं तु कथयामः वसुधैव कुटुम्बकं ग्लोबल् इति अस्ति इदमेव न तत्र मध्ये एक डेलोस् कमिटी रिपोर्ट् आगतम् आसीत् शिक्षा कृते तत्र चत्वारि आधारभूतस्तम्भानि उक्तानि आसन् एकमासीत् लर्निङ्ग् टु नो ज्ञातुं शिक्षा ज्ञानं तृतीयं नेत्रं तदेव अस्ति मुख्यं लर्निङ्ग् टु लिव् टुगेदर् कः सन्देशः ऋग्वेदस्य सङ्गच्छध्वं संवदध्वं सम्वो मनांसि जानता तृतीयस्तम्भः अस्ति लर्निङ्ग् टु डू कर्मण्येवाधिकारस्ति तदेव अस्ति पुनः अस्ति लर्निङ्ग् टु बी मनुष्य बनो मनुर्भव अन्ताराष्ट्रियस्तरे शिक्षासन्दर्भे एते चत्वारः स्तम्भाः मूलतः संस्कृतात् एव सन्ति महोदय संस्कृतसंवर्धनप्रतिष्ठानस्य भावियोजनाः काः काः इति वक्तव्यं प्रत्येकं भाषायाः विभिन्नानि प्रयोजनानि भवन्ति संस्कृतस्य अपि विभिन्नानि प्रयोजनानि सन्ति संस्कृते केवलं साहित्यं नास्ति जनाः स्वयं गीतां पठितुं योग्याः भवेयुः जनाः योगशास्त्रं पठितुं समर्थाः भवेयुः जनाः आयुर्वेदं पठितुं समर्थाः भवेयुः अतः योगार्थं संस्कृतम् आयुर्वेदार्थं संस्कृतं गीतार्थं संस्कृतं वेदान्तार्थं संस्कृतम् अधुना ज्योतिषकृते संस्कृतं नाट्यशास्त्रस्य कृते संस्कृतं सङ्गीतस्य कृते संस्कृतं गणितस्य कृते संस्कृतं तु संस्कृतसंवर्धनप्रतिष्ठानद्वारा एक विशिष्टयोजना स्वीकृता अस्ति प्रत्येकं विषयम् अधिकृत्य भाषायाः स्वरूपं यथा भवेत् तदनुगुणं संस्कृतस्य अपि रूपं भवेत् तस्मिन् सन्दर्भेपि वयं कार्यं कुर्मः संस्कृतस्य अधिकाधिकप्रचारप्रसाराय प्रशासनपक्षतः किमस्ति करणीयम् इति भाषा केवलं प्रशासनद्वारा न आगच्छति सत्यं भाषा तु जनानां द्वारा जन आन्दोलनरूपेण आगच्छति यथा एका प्रसिद्धा संस्था संस्कृतभारती अस्ति तया प्रारम्भिकस्तरे भाषा पाठिता अधुना जनाः केवलं तावत्पर्यन्तं भवेयुः इति अस्माभिः न चिन्तनीयम् अग्रे अग्रे गच्छामः एव परन्तु प्रारम्भिकस्तरे न जाने कति जनाः अधुना संस्कृतं वक्तुं समर्थाः सन्ति प्रशासनद्वारा न निजप्रयासेन हा प्रशासनं साहाय्यं करोति शोभनोऽयं संवादः महोदय वार्तावल्या सह संवादाय भवतां धन्यवादः भवतामपि धन्यवादः